नमः श्रीयतिराजाय विवेकानन्दसूरये सच्चित्सुखस्वरूपाय स्वामिने तापहारिणे स्वामिने तापहारिणे। यः अभेदेकत्व संख्या विचारः जातः ग्रन्थे किमस्ति इति मूलभागे कश्चन भागः पृष्टः अस्माभिः। इदानीं किञ्चित् विशेषरूपेण अत्र पश्यामः। अभेदेकत्व संख्या व्यवहारः अस्ति किमर्थमिति चेत् उपसर्जनपदार्थे संख्याभानम् अस्ति वा न वा इत्यत्र अयं भागः आरब्धः। पूर्वं कः प्रसङ्गः आसीत्? वृत्तिप्रसङ्गः आसीत्। अतः वृत्तिप्रसङ्गात् अभेदैकत्व संख्या वृत्तौ भासते वा न वा। न केवलं राजपुरुषः इति एकस्मिन् स्थले अयं संशयः न, सर्वत्र समासेषु उपसर्जनपदार्थे संख्याभानम् अस्ति वा न वा। सर्वत्र समासेषु उपसर्जनपदार्थे संख्याभानम् अस्ति वा न वा इत्येतदर्थम् इदं प्रकरणम् आरब्धम्। इत्युक्ते उपसर्जनपदार्थः संख्यावान् भवति। उपसर्जनपदार्थः संख्यावान् भवति, परन्तु तत्र भासमाना संख्या एकत्वादिरूपेण, द्वित्वादिरूपेण, त्रित्वादिरूपेण भासते वा न वा, अथवा संख्या सामान्यं भासते वा इति विचारः। तदर्थम् इदं प्रकरणम् आरब्धम्। अभेदेकत्व संख्या निरूपणम् अधीतमेव पुनः क्रमशः पश्यामः। राज्ञः पुरुषः, परन्तु युष्माभिः प्रक्रिया वक्तव्या सम्यक्। राज्ञः पुरुषः इति लौकिकविग्रहवाक्ये राजन्यस्पुरुषासु इति षष्ठी इति सूत्रेण तत्पुरुषसमासे समासत्वात् प्रातिपदिकसंज्ञा सूत्रमपि लेखनीयम्। अस्य सूत्रेण प्रातिपदिकसंज्ञायां सुपोधातु प्रातिपदिकयोः सूत्रेण सुपः लुकि, प्रथमानिर्दिष्टं सूत्रेण उपसर्जनसंज्ञायां पूर्वेण सूत्रेण पूर्वनुपाते तत्र नकारलोपः वक्तव्यः, नलोपः प्रातिपदिकान्तस्य। राजपुरुष इति जाते विशिष्टात् सुपि ऋत्वे विसर्गे राजपुरुषः इति रूपं भवति। समासे प्रायः प्रक्रिया एकविधा एव भवति। सूत्रं भिद्यते, समासविधायकसूत्रं भिद्यते, अन्यत् सर्वं समानं। प्रातिपदिकसंज्ञा लुक् विशिष्टात् सुपु ऋसर्गः, कुत्रचित् स्थलद्वये सूत्रभेदः भवति, तावदेव। राज्ञः पुरुषः इति विग्रहवाक्ये राज्ञः पुरुषः इति पदद्वयं वर्तते वाक्ये। उभयत्रापि शुभादीनां श्रवणमस्ति। शुभादीनां श्रूयमाणत्वेन लिङ्गसंख्यादयः भासन्ते। यदा समासः भवति राजपुरुषः इति वृत्तौ तावत् समुदायात् विभक्तिः अस्ति। विभक्तिसत्त्वेपि उपसर्जनपदार्थे राज्ञी संख्याभानम् अस्ति वा न वा। यदि उपसर्जनपदार्थे राज्ञी संख्याभानम् अस्ति वा न वा इति संशयः कथम् आगतः? तत्र विभक्तिः नास्ति। अतः उपसर्जनपदार्थे राज्ञी विभक्तेः अभावात् संख्याविशेषाणां प्रतीतिः भवति न वेति सन्देहः। पश्यन्तु, संख्याविशेषः नाम एकत्व द्वित्व बहुत्वानां। तत्र राजपुरुषः इत्युक्ते सन्देहः खलु, राज्ञः पुरुषो वा राज्ञोः पुरुषो वा राज्ञां पुरुषो वा इति भवति। अतः सर्वत्र संख्याविशेषाणां भानं
अस्ति वा नास्ति वा इति सन्देहः जायते। संख्या प्रतीयते इति वक्तुं न शक्यते। कुतः? तत्र विभक्तेः अभावात्, लुकालुप्तः, अतः विभक्तेरभावात् तत्र संख्या अस्ति इति वक्तुं न शक्यते। नाम विभक्त्युत्पत्तिः न भवति इत्यपि वक्तुं न शक्यते। कुतः? प्रातिपदिकं तावत् सत्वं भवति, नाम लिङ्गसङ्ख्यान्वययोग्यत्वं भवति इति कृत्वा तत्र न भवति नाम विभक्तिः न भवति इति वक्तुमपि न युज्यते। कुतः? लिङ्गसङ्ख्यान्वययोग्यत्वात्। लिङ्गसङ्ख्यान्वययोग्यत्वं कस्य वर्तते? प्रातिपदिकस्य। अतः अवश्यं विभक्त्या भाव्यमेव। अत्र भासमाना संख्या एव, अतः तत्र उपसर्जनपदार्थे संख्याभानम् अस्ति। सा संख्या का इत्युक्ते तत्र भासमाना संख्या अभेदैकत्व संख्या इति भर्तृहरेः अभिप्रायः। अस्याः अभेदैकत्व संख्यायाः विगलित भेद संख्या व्यवहारः, विगलित भेद संख्या व्यवहारः इत्यपि व्यवहारः अस्ति। काशिका व्याख्यानमस्ति भूषणसारस्य, तत्र काशिकाकारेण एवं लिखितं वर्तते विगलित भेद संख्या इति। अभेदैकत्व संख्यायाः अपरं नाम विगलित भेद संख्या इत्यपि व्यवहारः वर्तते। अत्र संख्याभान विषये एवं पक्षाः वर्तन्ते। अभेदैकत्व संख्या वृत्तौ भासते इति सिद्धान्त प्रतिपादनम्। तत्र संख्या विशेषाणाम् अविभागेन अवस्थानमिति प्रथमः पक्षः। उपरि वाक्यं तावत् सिद्धान्तः। अभेदैकत्व संख्या वृत्तो भासते, उपसर्जन पदार्थे भासमाना संख्या अभेदैकत्व संख्या। तत्र विप्रतिपत्तिः तत्र संख्या विशेषाणाम् अविभागेन नाम विभागाभावेन अवस्थानं भवति इति प्रथमः पक्षः। द्वितीयः पक्षः कः इत्युक्ते परित्यक्त विशेषं संख्यासामान्यम् इति द्वितीयः पक्षः। संख्या प्रतीतिरेव नास्ति इति तृतीयः पक्षः। कृतं? इदानीं मूलं पठन्तु। वृत्तिप्रसङ्गात् दृष्टान्तेन उपपादयति। अभेदैकत्व संख्यायाः वृत्तौ भानमिति स्थितिः कपिञ्जलालम्भवाक्ये त्रित्वं न्यायात् यथोच्यते इति प्रथमभागेन किं लभ्यते? अभेदैकत्व संख्या वृत्तौ भासते इत्येतावत्पर्यन्तमेव लभ्यते। द्वितीया पङ्क्तिरस्ति खलु, नाम प्रथमपक्षः संख्याविशेषाणाम् अविभागेन अवस्थानमिति। तत् कथं लभ्यते? यथौषधिरसाः सर्वे मधुन्याहितशक्तयः अविभागेन वर्तन्ते संख्यां तां तादृशीं विदुः इत्यनेन तल्लभ्यते। अभेदैकत्व संख्या नाम अभेदेन एकत्व संख्या, अभेदैकत्व संख्या। अभेदेन न भेदः अभेदः, तेन अभेदेन, अभेदेन अभेदेन एकत्व संख्या, अभेदैकत्व संख्या। अभेदेन नाम विभागरहितेन, अविभागेन एकत्व संख्या, एकत्वादि संख्या नाम संख्यात्वेन रूपेण भासते। संख्यात्वेन रूपेण तत्र संख्या भासते। एवञ्च अभेदैकत्व संख्यायाः वृत्तौ भानम् एवं निरूपितं गुरुणा भर्तृहरिणा। अभेदैकत्व संख्या वा तत्र अन्येव उपजायते, संसर्गरूपं संख्यानम् अविभक्तं तदुच्यते। तत्र वाक्यपदीये कारिका बाहुल्यमस्ति, तत्र कतिपयकारिकाः अत्र उद्धृताः वर्तन्ते। वृत्तौ उपसर्जनपदार्थ अस्माभिः अधीतमेव। वृत्तौ उपसर्जनपदार्थस्य सत्त्वभूतत्वेन इदं कदापि न विस्मर्तव्यं। प्रातिपदिकं सर्वथा सत्त्वमेव भवति। सत्त्वभूतत्वेन सत्त्वस्य लिङ्गसङ्ख्यादियोग्यस्य आवश्यकत्वेन, यदि सत्त्वं प्रातिपदिकं भवति चेत् लिङ्गेन संख्यया च अवश्यं भाव्यम्। अतः लिङ्गसङ्ख्यादियोजित आवश्यकत्वेन निस्सङ्ख्या इति वक्तुं न शक्यते।
सन्देहः कः आसीत् उपसर्जनपदार्थे संख्याभानं भवति वा न वा इति। इत्युक्ते तत्र संख्या नास्ति, विभक्तिः नास्ति, विभक्तिः नास्ति इति कृत्वा संख्याभानं नास्ति इति वक्तुं कदापि न शक्यते। कुतः? प्रातिपदिकं सत्वमस्ति। एवं सत्वस्य लिङ्गसंख्यादियोग्यस्य आवश्यकता, सत्वस्य प्रातिपदिकस्य लिङ्गसंख्यादियोग्यस्य आवश्यकत्वेन निस्संख्या इति वक्तुं न शक्यते। विशेषणेकत्व द्वित्व बहुत्वादि संख्याः भासन्ते इत्यपि वक्तुं न पार्यते। नाम एकत्वं भासते, द्वित्वं भासते, नाम एकत्व संख्या, द्वित्व संख्या, बहुत्व संख्या इति वक्तुमपि न शक्यते। कुतः? विशेषण एकत्व द्वित्व बहुत्वादि संख्याः भासन्ते इत्यपि वक्तुं न शक्यते। कुतः? तत्तद्वचन बोधक विभक्तीनाम् अभावात्। तत्र एकत्व संख्या ह्यः भवता उक्तं खलु, वृक्षालता शाखाः, वृक्षलता शाखाः, तत्र कस्याः विभक्तेः भानं? नाम तत्तद्बोधक विभक्तिः यदि स्यात् तत्र द्विवचनं, द्वित्वे द्विवचनं, बहुत्वे बहुवचनम् इति वक्तुं शक्यते। परन्तु तत्तत् पदबोधकं किमपि चिह्नं नास्ति, विभक्तिः नास्ति इति कृत्वा द्वित्वस्य वा त्रित्वस्य वा तत्र भानं भवति इति वक्तुं न शक्यते। कुत्र? उपसर्जनपदार्थे। तत्तद्वचनबोधक विभक्तीनाम् अभावात्। एवञ्च उपसर्जनपदार्थे संख्या भासते इति, यदि संख्या भासते इति प्रथमः सर्वसिद्धान्तः। अभेदेकत्व संख्यायाः वृत्तौ भानमिति स्थितिः कपिञ्जलालम्भवाक्ये त्रित्वं न्यायात् यथोच्यते इति सर्वसिद्ध परमसिद्धान्तः। अतः अभेदेकत्व संख्या प्रतीयते खलु इति प्रतिपादितम्। एवञ्च अभेदः, भेदः नाम कः प्रकृते? भेदः नाम एकद्व्यादि संख्यानां परस्पर विरोधः खलु। लोके तु वयं पश्यामः, अत्र भेदः, फस्ट् क्लास् कस्य आगतं, सेकेण्ड् क्लास् कस्य आगतं, थर्ड् क्लास् कस्य आगतं, अनुत्तीर्णः कः, अत्र भेदः अस्ति। प्रकृते भेदः कः इत्युक्ते, भेदः नाम अभेदैकत्व संख्या इत्यत्र भेदः नाम एकद्व्यादि संख्यानां परस्परं विरोधः। सः विरोधः यस्यां नास्ति, यस्यां संख्यायां द्वित्वादयः नाम द्वित्वबहुत्वादयः, द्वित्वं बहुत्वादयः, द्वित्वं वा बहुत्वं वा स्वविरोधं परित्यज्य वर्तन्ते यस्यां संख्यायां, सा संख्या अभेदेकत्व संख्या। इत्युक्ते संख्या सामान्यं भासते। अभेदः नाम भेदाभावः। अभेदेन अविभागेन एकत्व संख्या एकत्वादि संख्या, तेन एकत्व द्वित्वादि संख्यानाम् अविभागेन भानम् इत्यर्थः लभ्यते। कुत्र? एकत्व द्वित्वादि संख्यानाम् अविभागेन भानं कुत्र भवति? उपसर्जन पदार्थे। तथा च उपसर्जन पदार्थः संख्या सामान्यवत्वेन प्रतीयते। एवञ्च संख्यावान् उपसर्जन पदार्थः। उपसर्जन पदार्थः कः? संख्यावान् उपसर्जन पदार्थः। संख्यावान् उपसर्जन पदार्थः। वस्तुतस्तु अभेदेकत्व आलोच्यमाने अभेद संख्या इत्येव व्यवहारः युक्तः। कुतः? अभेद संख्या इत्येव व्यवहारः युक्तः। परन्तु कपिञ्जलान् आलभेत इत्यत्र यथा बहुवचने श्रुतेपि बहुत्वबोधक संख्यासु त्रित्वसंख्यायाः एव प्रथमम् उपस्थितिः। नाम तत्र आलम्बनं कर्तव्यं। वसन्ताय कपिञ्जलान् आलभेत इति वाक्यं, सम्पूर्णं वाक्यम्। आलम्बनं बहूनां कर्तुं शक्यते खलु। आलम्बनं बहूनां नाम चतुर्णां कर्तुं शक्यते, पञ्चानां वा कर्तुं शक्यते। परन्तु अत्र का विभक्तिः श्रूयते? षष् बहुत्वबोधकः भवति।
प्रत्ययः अतः आलम्बनं त्रयाणां कर्तव्यं वा इति संशयः भवति चेत् गणना भवति खलु बहुत्वगणनायां प्रथमतः त्रित्वस्यैव भानमस्ति त्रयः चत्वारः अतः प्रथमोपस्थितिः कस्य त्रित्वस्य अतः प्रथमातिक्रमे कारणाभावात् त्रयाणामेव आलम्बनं कर्तव्यम् इति स्थितिः अतः तस्य त्यागे मानाभावात् नाम बहुत्वगणनायां त्रित्वस्यैव प्रथम उपस्थितिः इति कृत्वा प्रथमातिक्रमे कारणाभावात् तत्र प्रथमातिक्रमणे लिखितं परन्तु मञ्जूषायां पाठः प्रथमातिक्रमे कारणाभावः इति क्रमणे इति नास्ति परन्तु व्यवहारः सर्वत्र प्रथमातिक्रमणे कारणाभावः इति अस्ति परन्तु सांप्रदायिकः पाठः प्रथमातिक्रमे कारणाभावः इति अस्ति अतः त्रयाणाम् आलम्बनं कर्तव्यमिति निश्चीयते त्रयाणामेव आलम्बनं कर्तव्यम् कुत्र कपिञ्जलाधिकरणे तर्हि प्रकृते कः उपयोगः इति चेत् तथा नाम यथा कपिञ्जलाधिकरणे प्रथमातिक्रमे कारणाभावात् त्रयाणामेव आलम्बनं भवति तथा प्रकृते संख्यापदमस्ति संख्यापदश्रवणात् प्रथमोपस्थितसंख्यायाः उपस्थितौ नाम संख्याज्ञानम् इत्युक्ते एकत्वस्य अनन्तरं द्वित्वस्य अनन्तरं बहुत्वस्य च प्रतीतिः भवति अतः संख्यापदश्रवणात् प्रथमोपस्थितायाः संख्यायाः एव ग्रहणं कर्तव्यं प्रथमातिक्रमे कारणाभावात् उपस्थितौ तस्याः नाम प्रथमोपस्थितसंख्यायाः त्यागे मानाभावात् सा संख्या एकत्वसंख्या इत्यभिधीयते नाम उपसर्जनपदार्थे भासमाना संख्या एकत्वसंख्या नाम एतावत्पर्यन्तं संख्याविशेषाणां प्रतीतिः नाम द्वित्वस्य बहुत्वस्य च यद्वचनमस्ति तत्सर्वं नागतम् अतः प्रथमातिक्रमे कारणाभावात् तत्र प्रतीयमाना संख्या एकत्वसंख्या एवं त्यागे मानाभावात् सा संख्या एकत्वसंख्या इति अभिधीयते अत एव प्राभाकराः यथा कपिञ्जलान् आलभेत इति श्रौतवाक्ये प्रत्यासक्तिन्यायः चिन्तितं परिशेषन्यायः प्रत्यासक्तिन्यायः त्रित्वस्य भानं तथा वृत्तौ संख्यात्वेनैव एकत्वादि संख्यानाम् उपस्थित्या उपस्थितसंख्यासु एकत्वस्यैव प्राथम्यात् भानम् यथा बहुत्वगणनायां त्रित्वस्यैव प्रथम उपस्थितिः तद्वदेव संख्यासु प्रथमतः एकत्वसंख्यायाः एव उपस्थितिः भवति इति कृत्वा तस्यैव ग्रहणं कर्तव्यम् एतत् सर्वं मनसि निधाय दीक्षितः अवमर्थं कारिकारूपेण लिखितवान् अभेदेकत्वसंख्यायाः वृत्तौ भानमिति स्थितिः कपिञ्जलालम्भवाक्ये त्रित्वं न्यायात् यथोच्यते नाम कपिञ्जलालम्भवाक्ये त्रित्वं न्यायात् यथा उच्यते तथा अभेदेकत्वसंख्यायाः वृत्तौ भानं भवति वस्तुतः अयम् आशयः कस्य भट्टोजीदीक्षितस्य खलु मूलभागः कः वैयाकरणमतोन्मज्जनकारिकाः तासां कारिकाणां व्याख्यानमस्ति वैयाकरणभूषणं तत् कष्टमस्ति इति कृत्वा सारः लिखितवान् कः कौण्डभट्टः एवञ्च अभेदेक एतावत्पर्यन्तम् अवगतं खलु किं ज्ञातं भोः भवतां नाम किं मध्ये मणिः भवतां नाम किं नाम सौम्या सजना कान्याग किम् अवगतम् एतावत्पर्यन्तं मैक् अस्ति वा मैक् अस्माकं शब्दप्रमाणकाः वयं शब्दप्रमाणकाः खलु मैकासुरः तद्विना वक्तुं न शक्यते किम् अवगतं स्वेच्छया वक्तव्यं चिन्ता न कर्तव्या किं ज्ञातं किं न ज्ञातमिति भवतां नाम किं
अवै तन्मयः तन्मयत्वमस्ति अत्रस्य कक्षायां किम् अवगतं नाम तत्र भीतिः न कर्तव्या यद् अवगतं तत् सामान्यतया पश्यन्तु वयं बाल्यकाले सैकल् अभ्यासं कुर्मः खलु एकवारम् आयाति वा पतामः अथापि त्यजामो वा पुनः पतामः वारपञ्चकं पतामः अथापि न त्यजामः एवं न वा किम् अवगतम् अत्र एतावत्पर्यन्तं किं पिक्चर् आगतम् उपसर्जन पदे संख्यायाः भानं कथमस्ति संख्यायाः भानं भवति वा भवति न वा इति तत्र एकत्वस्य द्वित्वस्य त्रित्वस्य वा भानं भवति तत्र किं प्रमाणम् उक्तं संख्याभानम् अस्ति इत्यत्र किं प्रमाणम् कपिञ्जल अधिकरणं किम् अधिकरणं कपिञ्जलाधिकरणम् अतः उपसर्जन पदार्थे संख्याभानम् अस्ति वा नास्ति वा अस्ति अस्ति प्रमाणं किं कपिञ्जलाधिकरणम् एवम् इदं सामान्यतः ज्ञायते चेत् अलम् उपसर्जन पदार्थे संख्याभानम् अस्ति तत्र प्रमाणं किं कपिञ्जलाधिकरणम् अभेदेकत्व संख्या कथं विग्रहः अभेदेन एकत्वम् अभेदेन एकत्व संख्या अभेदेकत्व संख्या अभेदेन एकत्व संख्या अभेदेकत्व संख्या परन्तु भवतां तु एका एव कक्षा नास्ति अहं जानामि तातरारकक्षाः भवन्ति एतत् बहु कष्टं भवति अहमपि ततः एव खलु आगतवान् परन्तु तत्र परिश्रमः इतोपि अधिकतया विधेयः कष्टं छात्रावस्थायाम् अहं जानामि भवति तत्र पाठाः भवन्ति परन्तु इतोपि किञ्चित् विशेषरूपेण कश्चन परिश्रमः विधेयः यदा भवतां समयः भवति तत्र चिन्तनं कर्तव्यं तत्त्वा उपविश्य किं जातं कथं निरूपितमित्येव रूपेण चिन्तनादिकं तु किञ्चित् अधिकं कर्तव्यम् अभेदेकत्वसंख्यायाः वृत्तो भानमिति स्थितिः कपिञ्जलालम्भवाक्ये त्रित्वं न्यायात् यथोच्यते एवञ्च अभेदेकत्वसंख्या इत्युक्ते सारः परमसारः संख्याविशेषाणाम् अविभागेन अवस्थानमिति आशयः संख्याविशेषाणाम् अविभागेन अवस्थानम् इति प्रकृतग्रन्थाशयः तर्हि कपिञ्जलाधिकरणम् इत्युक्तं खलु तत्र अधिकरणे किमस्ति पश्यामः इदम् अधिकरणम् एकादशाध्याये प्रथमपादे अष्टमम् अधिकरणम् तत्र अश्वमेधे एवं श्रूयते वसन्ताय कपिञ्जलाम् आलभेत इति वाक्येन किमुद्दिश्य किं विधीयते वसन्ताय वसन्तदेवताम् उद्दिश्य किं विधीयते आलम्बनं विधीयते वसन्ताय कपिञ्जलान् आलभेत वसन्तदेवताम् उद्दिश्य आलम्बनं विधीयते तच्च आलम्बनं कीदृशमिति चेत् बहुत्वावच्छिन्न कपिञ्जलालम्बनं विधीयते कपिञ्जलान् बहुवचनं खलु बहुत्वावच्छिन्न कपिञ्जलालम्बनं विधीयते कामुद्दिश्य वसन्तदेवताम् उद्दिश्य तर्हि बहुत्वं नाम किम् तत्र अस्माकम् आशयः खलु त्रयाणां वा चतुर्णां वा पञ्चानां वा इति पूर्वम् अस्माभिः अधीतं तत्र कथं तर्हि बहुत्वं च त्रित्व चतुष्ट्वादि परार्थपर्यन्त संख्याकः धर्मविशेषः अवगतं न के तत्र बहुत्वं नाम त्रित्वं चतुष्ट्वम् इति भवति खलु एकः द्वौ बहवः एकः इत्युक्ते एक एव द्वौ इत्युक्तौ द्वावेव बहवः इत्युक्ते त्रयः अपि बहवः भवन्ति चत्वारः अपि बहवः भवन्ति दश अपि बहवः भवन्ति न तु
त्रित्वचतुष्ट्वाजन्यतमत्वं ततश्च तावतां प्राप्तौ समुच्चयेन अस्तु समेषाम् आलम्बनं भवतु इति चेत् समुच्चयेन मिलित्वा समुच्चयः श्रुतं वा पदं कुत्रागतं चार्थाः समुच्चयः मिलितानाम् अतः समुच्चयेन अनुष्ठान असम्भवात् तद्व्याप्य संख्यासु अवतरत् आलम्बनं त्रित्वचतुष्ट्वादिषु विश्राम्यति त्रित्वं वा चतुष्टवं वा विश्राम्यति इति स्वेच्छया त्रयः चत्वारः पञ्च वा इति नियमः नास्ति अनियमः अस्ति अतः आलब्धव्या इति पूर्वपक्षयित्वा यो हि चतुष्ट्वादि संख्याम् उपादत्ते न तेन तदन्तर्भूतं त्यक्तुं शक्यम् त्रित्वम् उपादानेन तु अनन्तर्भूतं चतुष्ट्वादिकं वर्जयितुं शक्यम् अतः अवश्यं भावित्वात् बहुत्वगणनाया प्रथमोपस्थितत्वात् लाघवाच्च त्रयः एव आलब्धव्याः इति निर्णीया बहुत्वेन बहुवचनार्थे इति सिद्धान्तितम् बहुत्वगणनायां त्रित्वस्य प्रथमोपस्थितत्वेन बहुवचनेन त्रित्वमेव यथा भासते तथा प्रकृतेऽपि तथा प्रकृतेऽपि इत्युक्ते अभेदैकत्व संख्या व्यवहारे उपसर्जन पद नाम प्रकृते इत्युक्ते उपसर्जन पदार्थे यथा अधिकरण स्वरूपम् उच्यते प्रकृते इत्युक्ते उपसर्जन पदार्थे इत्येव अर्थः चिन्तनीयः अतः प्रकृतेऽपि विशेष संख्या बोधकाभावस्थले पश्यन्तु विशेष संख्या बोधक अभावस्थले नाम सर्वत्र उपसर्जन पदार्थे संख्याभानं नास्ति तत्र एकत्व संख्यायाः वा द्वित्व संख्यायाः वा बहुत्व संख्यायाः वा इति ज्ञानं नास्ति कुतः तत्तत् पदबोधक विभक्तिः नास्ति अतः विशेष संख्या बोधकाभावस्थले एकत्वस्य सर्वतः प्रथमम् उपस्थितत्वात् तत्र द्वित्वं वा द्वित्वं मास्तु बहुत्वं मास्तु परन्तु एकत्व संख्या नियततया भासते खलु कुतः प्रथमादिक्रमे कारणाभावात् अतः नियततया एकत्वस्य सर्वतः प्रथमोपस्थितत्वात् तत्यागे मानाभावात् प्रथमादिक्रमणे कारणाभावात् एकत्व संख्यां त्यक्त्वा तत्र द्वित्वं भासते बहुत्वं भासते इति वक्तुं न शक्यते प्रथमोपस्थितत्वात् तत्यागे मानाभावाच्च संख्यात्वेन एकत्वेन प्रतीयते कुत्र उपसर्जन पदार्थे अतः उपसर्जन पदार्थः संख्यावान् भवति विगलित विशेष धर्मस्य एकत्वस्यैव अभेदेकत्व पदार्थत्वात् एवञ्च अभेदेकत्व संख्यायाः वृत्तोभानमिति स्थितिः कपिञ्जलालम्भवाक्ये त्रित्वं न्यायात् यथोच्यते इति ग्रन्थभागेन किं लब्धमित्युक्ते संख्यात्वेन संख्यायाः भानं भवति विश्वरञ्जन जी विश्वरञ्जन खलु विश्वरञ्जन भवतः नाम राजद्वीपः राजा अस्ति राजपुरुषः राजद्वीपः एतावता किं जातम् उपसर्जन पदे संख्याभानं भवति वा न भवति वा इत्यस्मिन् विषये अभेदैकत्व संख्या निर्णय प्रकरणम् आरब्धम् अयं संशयः कथमागतः तत्र राजपुरुषः इत्यत्र विग्रहवाक्यः भवति वाक्यं भवति राज्ञः पुरुषः परन्तु समासे सति राजपुरुषः इत्यत्र उपसर्जन पदे अर्थात् राजपदे संख्या अस्ति वा न वा इति जिज्ञासा अस्ति तर्हि यदि संख्या अस्ति कस्य का संख्या बोध्यते एकत्व संख्या वा द्वित्व संख्या वा बहुत्व संख्या वा संख्या सुतरां भवति वा न भवति वा
विभक्तिः संख्यानां विभक्तिः विभक्तिः भवति भवति वा तत्र न दृश्यते खलु तस्य लुक् जातं परन्तु आ। प्रातिपदिकं सत्वं भवति इति कृत्वा तत्र विभक्तिः आसीत् इति अतः वक्तुं शक्यते। सुतरां न भवति इति वक्तुं न शक्यते कुतः प्रातिपदिकं सत्वमस्ति तदा कपिञ्जलान् आलम्भेत कपिञ्जलान् आलभेत कपिञ्जलान् आलभेत इति तत्र प्रमाणमस्ति बहुत्वगणनायां यथा आदौ त्रित्वस्यैव भानं भवति तथैव संख्यागणनायामपि आदौ एकत्वस्यैव भानं भवति इति कृत्वा राजपुरुषः इत्यत्र उपसर्जनपदे सामान्यतया संख्यायाः भानमस्ति अतः उपसर्जनपदार्थः संख्यावान् भवति इति कारिकार्थः कपिञ्जलान् इत्यत्र बहुत्वस्य भानं भवति त्रित्वस्य भानं भवति पुनः राजपुरुषः इत्यत्र एकत्वस्य भानं भवति किमपि उदाहरणम् अस्ति यत्र द्वित्वस्य भानं तत् आगच्छति कुत्र द्वित्वस्य इदानीं भवतां प्रश्नोऽपि पुनः कपिञ्जलान् इत्यत्र बहुत्वस्य भानमस्ति त्रित्वस्य भानमस्ति राजपुरुषः इत्यत्र एकत्वस्य भानमस्ति एतावता न निश्चितम् तत्र युक्तिः का प्रदर्शिता गणनायां बहुत्वस्यैव प्रथमम् उपस्थितिः अतः प्रथमातिक्रमे कारणाभावात् त्रयाणामेव आलम्बनम् अत्रापि राजपुरुषः इत्यत् सन्देहः अस्ति एकत्वस्य वा द्वित्वस्य वा बहुत्वस्य वा नाम संख्यायाः प्रतीतिः इति चेत् तं न्यायं स्वीकृत्य प्रथमातिक्रमे कारणाभावात् एकत्वसंख्यायाः त्यागे मानं नास्ति इति कृत्वा एकत्वसंख्या संख्यासामान्यं तत्र भासते इति एतावता आगतम् परन्तु अयं सिद्धान्तः वा पूर्वपक्षो वा इति एतावता नैव निश्चितम् कुतः अयं प्रश्नः तिष्ठत्येव राजपुरुषः इत्युक्ते राज्ञः पुरुषो वा राज्ञोः पुरुषो वा राज्ञां पुरुषो वा इति संशयः अस्ति तत्तु वक्तव्यम् एतेषां प्रश्नस्य आशयः भवति द्वित्वस्य कुत्र भानम् उदाहरणं बहुत्वस्य कुत्र भानं तत्र लिखितं क्रमशः अस्ति एवञ्च अत्र एतावत्पर्यन्तं कारिकाभागः जातः तत्र पक्षत्रयमस्ति इति चिन्तितं खलु तत्र प्रथमपक्षः संख्याविशेषाणाम् अविभागेन सत्वम् अभेदेकत्वसंख्या नाम संख्याविशेषाः के संख्याविशेषाणां नाम एकत्व द्वित्वादि संख्याविशेषाणाम् अविभागेन संख्यात्वेनैव रूपेण नाम एकत्वं द्वित्वं बहुत्वम् इति भेदः नास्ति सामान्यरूपेण नाम पश्यन्तु प्रथमवर्षीयाः सर्वे आगच्छन्तु द्वितीयवर्षीयाः सर्वे आगच्छन्तु भेदः छात्राः सर्वे आगच्छन्तु सामान्यः धर्मः एवम् अतः अविभागेन संख्यात्वेन रूपेण सत्वं स्थितिः अभेदेकत्व संख्या अत्र विरोध परिहारेण द्वित्वादि संख्याः एकत्र वर्तन्ते इत्यत्र भर्तृहरिणा दृष्टान्तत्वेन कारिकेशा प्रदर्शिता नाम अस्माकं संशयः अस्ति खलु द्वित्वस्य भानं त्रित्वस्य भानं भवति वा न वा इत्युक्ते विरोध परिहारेण विरोधं स्वतः एव गच्छति कथं द्वित्वादि संख्याः एकत्रैव वर्तन्ते नाम प्रथमातिक्रमे कारणाभावात् या संख्या प्रथमतः उपस्थिता तत्र विरोधः यथा न स्यात् तत्रैव सर्वसंख्याभानं भवति अविभागेन भवति इत्यत्र यथो औषधिरसा मधुन्याहितशक्तयः अविभागेन वर्तन्ते तां संख्यां तादृशीं विदुः यथा ओषधिरसाः यथा सर्वा मधुनि आहितशक्तयः मधुनि माक्षिके मधुपदार्थे आहिताः स्थापिताः तत्र विविच्य अस्मिन् बिन्दौ ओषधिगुणः अस्मिन् बिन्दौ औषधगुणः इति विवच्य न केवलं तत्र इदानीं सिरप् भवति पैराशूट् माल सिरप् किमपि भवति 1 स्पून् पिबामः तत्र प्रत्येकस्मिन् बिन्दौ अत्रैव औषधगुणः अस्ति अत्रैव औषधगुणः इति वक्तुं न शक्यते समुदाये भवति नाम अविभागेन वर्तते अविभागेन
अभेदेन एकत्व संख्या एकत्वादि संख्या इत्यर्थः। उदाहरणं मक्षिकाभिः संगृहीते मधुनि तत्तु कुतश्चित् आनयन्ति, आनीय एकत्र स्थापयन्ति। संगृहीते मधुनि सर्वे पुष्परसाः स्थापित निज सूक्ष्म स्वरूपाः भेद अपरिचयेन वर्तन्ते। तत्र भेदः नास्ति, भेद अपरिचयेन एकत्र वर्तन्ते मधुनि। तथा वृत्तौ उपसर्जन पदार्थगताम् अभेदेकत्व संख्या सामान्य रूपां संख्यां सर्वसंख्या विशेष अविभागापन्नां विदुः इति कारिकार्थः। यथा तत्र विभागः कर्तुं न शक्यः तथा उपसर्जन पदार्थेपि संख्यात्वेनैव संख्यासामान्यं भवति। नाम द्वित्व बहुत्वादीनां विरोधपुरस्सरम्। यथा मधुनि विद्यमानाः अपि तत्तत् पुष्परसाः तत्तद्रूपेण न प्रतीयन्ते। तत्र एकः धर्मः इति भवति, परन्तु मिलित्वैव तेषां भानं भवति, पार्थक्येन तेषां भानं न भवति। मधुनि विद्यमानाः अपि तत्तत् पुष्परसाः तत्तद्रूपेण न प्रतीयन्ते, किन्तु रसत्वेन रूपेण प्रतीयन्ते। तथा उपसर्जन पदार्थे सत्यपि एकत्वादि संख्याः विशेषरूपेण न भासन्ते। विशेषरूपेण नाम द्वित्व त्रित्वादि रूपेण न भासन्ते, किन्तु संख्यात्वेनैव भानं भवति। नाम इत्युक्ते छात्रत्वेनैव भानं भवति समेषाम्। प्रथमवर्षीयाः द्वितीयवर्षीयाः शोधच्छात्राः इत्येवं रूपेण विशेषरूपेण भानं नास्ति, छात्रत्वेनैव रूपेण सामान्यज्ञानं भवति, किन्तु संख्यात्वेन भानं भवति। सति निमित्ते तत्तद्रूपेण प्रतीयन्ते। यथा अनेन पृष्टं खलु कुत्र उदाहरणं भवितुम् अर्हति। सति निमित्ते तत्तद्रूपेण कुत्रचित् द्वित्वस्य भानम् अवश्यम् अङ्गीकर्तव्यं, कुत्रचित् बहुत्वस्य भानम् अवश्यम् अङ्गीकर्तव्यं। तादृशस्थलानि कानि द्रष्टव्यम्। किन्तु रसत्वेन तथा उपसर्जन पदार्थे सत्यपि एकत्वादि संख्याः विशेषरूपेण न भासन्ते, किन्तु संख्यात्वेनैव भानं भवति। सति निमित्ते तत्तद्रूपेण प्रतीयन्ते। तत्तद्रूपेण नाम उदाहरणं तावकः शौर्पिः इत्यादीनि। संख्यात्वेन रूपेण सर्वसंख्याभानमिति प्रथमपक्षतात्पर्यम्। प्रथमपक्षास संख्यात्वेन सर्वसंख्याभानं, तत्र सर्वाः संख्याः वर्तन्ते परन्तु संख्यासामान्यं तत्र भासते इति प्रथमः पक्षः। तर्हि संख्यात्वेन सर्वसंख्याभानम् इत्यत्र उदाहरणानि कानि चेत् पर्पादिभ्यष्ठनु। पर्पादिभ्यः नाम पर्पादिगणपठितेभ्यः स्थन् प्रत्ययः विहितः। इति विहितः स्थन् उपसर्जन पदार्थे पर्पे द्वित्वं संख्याविशेषं नियमेन बोधयति। नाम पर्पेण चरति पर्पिकः खलु। अत्र अयं पादो न भवतः, अयं किं करोति, हस्ताभ्यां खलु एवं करोति। पर्पेण एकवचनमस्ति, परन्तु पर्पिकः पर्पिः यः भवति उपसर्जन पदार्थ अत्र पश्यन्तु पर्पिकः इत्यस्ति। पर्पशब्दः स्थन् प्रत्ययः खलु। थकारस्य इकादेशे पर्पु इका पर्पिकः। अत्र कथम् एकार्थी भावः? एकार्थी भावो नाम कः? पृथक् उपस्थितानां पदानां समुदायशक्त्या विशिष्टार्थबोधकत्वं लिखितं वा? पुस्तके न लेखनीयं, मस्तके लेखनीयं। रिपोर्टर्स् भवन्ति खलु, सर् इति लिखन्ति, अतः मस्तके लेखनीयं। पृथक् उपस्थितानां पदानां समुदायशक्त्या विशिष्टार्थबोधकत्वम्। अत्र पृथक् पर्प पृथक् उपस्थितानि पदानि सन्ति वा? उपगोः अपत्यम्, उपगु एकमेव अस्ति।
तर्हि कथं तत्र एकार्थी भावः भवति? एकार्थी भावः न भवति चेत् कथं वृत्तिः तद्धितवृत्तिः भवति इति चेत् किं कर्तव्यम्? प्राक्टिस् अस्ति वा? प्रातिपदिकं किं? पर्पि। अत्र पृथक् उपस्थितानि पदानि न सन्ति। अत्र कः प्रत्ययः भवति? ष्ठन् प्रत्ययः कर्तव्यः। परन्तु ष्ठन् प्रत्ययः कर्तव्यः इत्युक्ते किम् आवश्यकम्? एकार्थी भावरूपसामर्थ्यम् आवश्यकम्। कृत् तद्धित समास एकशेष सनाद्यन्त धातुरूपासु पञ्चष्वपि वृत्तिरस्ति। अतः किं कर्तव्यम्? एकार्थी भावरूपसामर्थ्यम् अत्र आरोपणीयम्। नाम भावि प्रत्ययान्तर्भावेण इदानीम् अत्र एकार्थी भावरूपसामर्थ्यं कथम् आरोप्यते? भाविनि प्रत्ययः उत्पद्यते इति कृत्वा अत्र एकार्थी भावरूपसामर्थ्यम् आरोपणीयम्। आरोपितम् एकार्थी भावरूपसामर्थ्यं स्वीकृत्य अत्र प्रत्ययोत्पत्तिः भवति। इदानीम् आरोपितम् एकार्थी भावरूपसामर्थ्यं कुत्र अस्ति? प्रकृतौ प्रातिपदिके अस्ति। प्रत्ययः उत्पत्तिर्जाता खलु प्रत्ययोत्पत्तिः। अतः इदानीं प्रकृतनिष्ठम् एकार्थी भावरूपसामर्थ्यं कुत्र विश्राम्यति? प्रकृतिप्रत्ययसमुदाये विश्राम्यति। प्रथमतः अत्र अस्ति, अनन्तरं प्रत्ययः उत्पन्नः, अनन्तरम् उभयत्रापि प्रकृतिप्रत्ययसमुदाये विश्राम्यति। एवं तद्वत् पर्पिः इत्युक्ते पर्पाभ्यां जरति इति विग्रहः। तत्र नियमेन उपसर्जनपदार्थे द्वित्वं भासते। उपसर्जनपदार्थे पर्पे द्वित्वं संख्याविशेषं नियमेन बोधयति। यतः किं कारणं? तत्र एकत्वसंख्यायाः प्रतीतिः भवतु इति चेत् एकेन काष्ठपीठेन पङ्गोः चरणासम्भवात्। परन्तु लोके अहं दृष्टवान्, एकः एकेन हस्तेन गच्छति, तस्य हस्तोपि न भवति। दृष्टं वा अनुभूतं वा न वा? नाम प्रायः एवं गच्छति खलु, परन्तु कस्य एकः हस्तोपि न भवति, एकेन हस्तेन गच्छति। तत्र एकत्वं नियमेन भासते, अवगतं खलु? अतः नाम तदाप्ते एवं नासीत्। अतः यतः एकेन काष्ठपीठेन पङ्गोः चरणासम्भवात्, पर्पेण चरति, पर्पैः चरति इत्यर्थे वा रूपे भेदः नास्ति, परं पङ्गोः न्यूनाधिक्ये गम्येते। पर्पेण चरति, पर्पाभ्यां चरति, पर्पैः चरति इत्युक्ते रूपे न कोऽपि विशेषः, न्यूनं वा आधिक्यं वा। न्यूनम् इत्युक्ते अवयवस्य न्यूनता। द्वितीयः शूर्पादय् अन्यतरस्याम्। शूर्पात् ऐ प्रत्ययः भवति अन्यतरस्याम्। अनेन तृतीयान्तात् क्रीतम् इत्यर्थे ठक् प्रत्ययः विहितः। नाम ठक् ऐ च यथाक्रमं विहितौ। शूर्पेण क्रीतः, शूर्पाभ्यां क्रीतः, शूर्पैः क्रीतः इत्यर्थेषु शौर्पं शौर्पिकम्। यथा ठक् प्रत्ययः भवति ठसि इकादेशे शौर्पिकम् इति, अनुप्रत्ययः भवति चेत् शौर्पम् इति तु भवति। परन्तु अर्थभेदः दृश्यते। कथं? सर्वेषां संख्याविशेषाणां संख्यात्वेन तत्तदर्थविशेषाः भासन्ते। यदि प्रथमपक्ष, इतोपि बहूनि उदाहरणानि सन्ति सूत्रेषु, तत्तु क्रोडीकरणे प्रयोजनं किमपि नास्ति। अतः इदं द्वयम् अलम्। यद्यपि व्याख्यानेष्वपि अन्यानि उदाहरणानि स्यात्। अतः प्रथमपक्षस्य अयमाशयः। प्रथमपक्षः नाम कः? संख्याविशेषाणाम् अविभागेन अवस्थानम् इत्यस्य। अस्तु, इदानीं द्वितीयः पक्षः कः चेत् परित्यक्तविशेषं वा संख्यासामान्यं तत्।
परित्यक्त विशेषं वा संख्या सामान्यं तत् परित्यक्ता कथं केन केनापि कारणेन अज्ञाता विशेषाः के एकत्वत्वादि विशेषधर्माः यस्य एतादृशं यत् संख्या सामान्यं नाम सामान्यरूपा संख्या सैव च तत् अभेदेकत्ववाच्यम् इत्यक्षरार्थः कथमिति पश्यन्तु संख्यात्वेन रूपेण सर्वसंख्याभानमित्यर्थः प्रथमपक्षे प्रथमपक्षापेक्षया अत्र कश्चन विलक्षणः अतः प्रथमपक्षे किं तात्पर्यं संख्यात्वेन रूपेण सर्वसंख्याभानम् इति प्रथमपक्षतात्पर्यम् अस्मिन् द्वितीयपक्षे किं भवति संख्यात्वेन संख्या सामान्यस्यैव भानम् भेदः गृहीतो वा नाम संख्यात्वेन रूपेण सर्वसंख्यानां भानम् अत्र तावत् अस्मिन् पक्षे संख्यात्वेन संख्या सामान्यं नाम न भानं न विशेषस्येति पूर्वस्मात् विशेषः मत तर्हि भवतु एवञ्च प्रथमपक्षे किमागतं संख्यात्वेन सर्वसंख्याभानं द्वितीयपक्षे संख्यात्वेन संख्यासामान्यस्य भानं प्रथमपक्षे कश्चन विशेषः द्वितीयपक्षे कश्चन विशेषः एवं भेदस्वीकारे राजपुरुषः इत्यत्र कोऽपि भेद विशेषः भवति वा अस्माकं मुख्यमुदाहरणमस्ति राजपुरुषः तर्हि प्रथमपक्ष संख्याविशेषाणां भानं संख्यासामान्यस्य भानम् इत्युक्ते तत्र बोधे वैलक्षण्यं भवति वा इति चेत् मतद्वयेऽपि राजपुरुषः इत्यत्र संख्यावत् राजसम्बन्धी इति बोधः अवगतम् तत्र तु अयं प्रश्नः तिष्ठत्येव राज्ञः पुरुषो वा राज्ञः पुरुषो वा इति तु तत् चिन्ता नास्ति राज्ञोः पुरुषो वा राज्ञां पुरुषो वा इति प्रश्नः तिष्ठत्येव तस्य समाधानम् अस्माभिः वक्तव्यम् अतः मतद्वयेऽपि राजपुरुषः इत्यत्र संख्यावत् राजसम्बन्धी इति बोधः उक्तञ्च वाक्यपदीये हे वाक्यपदीयम् इत्यस्ति खलु कथं विग्रहः वाक्यपदीयम् अस्ति भवतां कोर्स् मध्ये अस्ति तर्हि वाक्यपदीयम् इत्यस्य कथं विग्रहः हे राजन् हे राजन् वाक्यञ्च पदञ्च वाक्यपदे किं वाक्यञ्च पदञ्च वाक्यपदे ते अधिकृत्य कृते ग्रन्थे वाक्यञ्च पदञ्च वाक्यपदे वाक्यपदे अधिकृत्य कृते ग्रन्थे वाक्यपदीयं नाम कः प्रत्ययः छ प्रत्ययस्य ईयादेशे वाक्यपदीयं वाक्यञ्च पदञ्च वाक्यपदे ते अधिकृत्य नाम वाक्यपदे अधिकृत्य कृते ग्रन्थे वाक्यपदीयम् इति व्यवहारः अत्रापि लघु प्रश्नः भवति वाक्यञ्च पदञ्च इत्युक्तं वाक्यपदीयमिति निर्देशः न युज्यते इति यतः प्रथमतः पदं भवति अनन्तरं खलु वाक्यं भवति तर्हि पदवाक्यं च वक्तव्यं खलु तर्हि वाक्यपदम् इति कथं वक्तुं शक्यते वाक्यस्य अभ्यर्हितत्वात् तत्र वाक्यशब्दस्य पूर्वं प्रयोगः भवन्तः क्वचित् गच्छन्ति इंटर्व्यू गच्छन्ति चेत् एवं पृच्छन्ति वाक्यपदीयम् इत्यस्य कः अर्थः तर्हि पदं प्रथमतः भवति खलु वाक्यम् अनन्तरं खलु पदवाक्यम् इति वक्तव्यं खलु चेत् अभ्यर्हितत्वं नाम पूजनीयमित्यर्थः नाम इदानीम् अस्ति नाम लघ्वक्षरं पूर्वम् इत्यस्ति खलु वासुदेवार्जुनो इत्यस्ति
तत्र लघ्वक्षरं पूर्वं खलु अर्जुनवासुदेवाभ्यां उय् इति वक्तव्यम्। एकं सूत्रम् अस्ति वासुदेवार्जुनाभ्यां उय्, वासुदेव अर्जुन। अत्र अल्पपदं किमस्ति? अर्जुन शब्दः, अर्जुनम्। अतः अर्जुनवासुदेवाभ्याम् इति खलु वक्तव्यम्। तर्हि कथं वासुदेव शब्दः अग्रे प्रयुक्तः इति चेत् अभ्यधितत्वा पूजनीयः इत्यर्थे। किमर्थमागतम् इदम्? उक्तं च वाक्यपदीये। किमुक्तं? भेदानां वा परित्यागात् संख्यात्मा स तथाविधः व्यापारात् जातिभागस्य भेदापोहेन वर्तते। नाम व्यक्तिरूपाणां संख्याविशेषाणां परित्यागात् तथाविधः नाम अभेदेकत्वस्वभावः कः? सः संख्यासामान्यरूपः। संख्यात्मा जातिभागस्य सामान्यरूपाभेद एकत्वस्य व्यापारात् संख्याविशेषाणाम् अन्यस्मात् व्यावर्तनरूपात् भेदापोहेन भेदानां भेद अपोहेन। अत्र भेदाः के? भेदानाम् एकत्व वित्वादीनाम् विशेषाणां निरासेन जातिरूपेण वर्तते इति कारिकार्थः। तत्र भेदानां के भेदाः? वित्तबहुत्वादि भेदाः तत्र सर्वेपि निरसनीयाः। सर्वसंख्यानां भानमिति कस्मिन् पक्षे? प्रथमपक्षे। नाम राजपुरुषः इत्यत्र प्रथमपक्षे संख्यात्वेन सर्वसंख्यानां नाम द्वित्वस्य त्रित्वस्यापि भानं भवति। द्वितीयपक्षे तावत् संख्या सामान्यं भासते। नाम भेदयोः उपस्थितिः अत्र न भवति। नाम द्वित्वस्य बहुत्वस्य च उपस्थितिः भानम् अत्र न भवति। संख्यात्वेन रूपेण संख्याभानम्। अवगतं वा? यथा वृत्तौ उपसर्जन पदार्थानामपि सत्वभूतत्व इदं पदम् अस्मान् न त्यजति। प्रातिपदिकं सत्वं सत्वं सत्वमिति अस्मान् उद्बोधयति। वृत्तौ उपसर्जन पदार्थानामपि सत्वभूतत्वात् संख्यायोगस्य आवश्यकत्वेन विशेष संख्याभावेन च सामान्य संख्यारूपस्य समस्त संख्या विशेष अनुगत भेदापोह रूपस्य अभेदेकत्वस्य भानात् राजपुरुषः इत्यादौ मतद्वयेपि संख्यावान् राजपदार्थः इत्येतावत् प्रतीयते। मतद्वयेपि नाम प्रथमपक्षे द्वितीयपक्षेपि संख्यावान् राजपदार्थः संख्यावान् राजपदार्थः इत्येव भासते। न तु अव्ययात् अर्थपदसंख्यः नापि घटादिवत् विशेषसंख्यावच्छिन्नः इति। कथं? संख्यात्वेन एकत्वादिसंख्याप्रतीतेः विशेषाणाम् एकत्र मधुनि संसर्गमिव उपसर्जनपदे सर्वसंख्याविशेषाणां संसर्गेण अवस्थानरूपम् अभेदेकत्वम्। कस्याः कारिकायाः उदाहरणमिदम्? अर्थः यथौषधिरसाः सर्वे मधुन्याहितशक्तयः अविभागेन वर्तन्ते संख्यां तां तादृशीं विदुः। संख्यात्वेन मधुनि संसर्गमिव उपसर्जनपदार्थे सर्वसंख्याविशेषाणां संसर्गेण अवस्थानरूपम् अभेदेकत्वम्। अस्मिन् पक्षे संख्यात्वेन संख्याविशेषाणां भानम्, मधुनि रसत्वेन सर्वविशेषाणां भानमिव प्रथमपक्षे। इदानीं तु इदं तु कदापि न विस्मर्तव्यम्। पक्षेऽस्मिन् इत्यस्य प्रथमपक्षे नाम यथौषधिरसाः सर्वे मधुन्याहितशक्तयः इति उदाहरणं प्रथमपक्षे इति प्रथमपक्षे दृष्टान्तप्रदर्शनम्। अतः संख्यात्वेन संख्याविशेषाणां तत्र भानं भवति। मधुनि रसत्वेन रसविशेषाणां भानमिव प्रथमपक्षे।
द्वितीये पक्षे इदानीं तु नाम द्वितीये पक्षे सर्वसंख्याविशेषानुगतं भेदापोहरूपम् अभेदेकत्वम् उक्तम् इति पूर्वस्मात् विशेषः नाम संख्यासामान्यं तत्र भासते। अत्र पक्षे संख्यात्वेन रूपेण संख्यासामान्यस्यैव भानं न तु विशेषस्य भानं न तु विशेषस्येति द्वितीयपक्षतात्पर्यम्। अत्र पक्षे संख्यात्वेन रूपेण संख्यासामान्यस्यैव भानं न तु संख्याविशेषस्य नाम संख्याविशेषः कुत्र कस्मिन् पक्षे प्रथमपक्षे अतः संख्याविशेषेति द्वितीयपक्षतात्पर्यम्। संख्यासामान्यस्यैव भानं न तु विशेषस्य इत्यत्र दृष्टान्ततया द्वे कारिके उदाहृते वाक्यपदीये नाम संख्याविशेषाणां भानमित्यत्र किम् उदाहरणं प्रदर्शितं यथौषधरसाः सर्वे मधुन्याहितशक्तयः इति प्रदर्शितम्। अत्र संख्यासामान्यं भासते इत्यत्र दृष्टान्तत्वेन एवं प्रदर्शितम्। अगृहीतविशेषेण यथा रूपेण रूपवान् प्रख्यायते न शुक्लादिर्भेदापोहस्तु गम्यते भेदरूप समावैसे तथा सत्यविवक्षिते भागः प्रकाशितः कश्चित् शास्त्रेङ्गत्वेन गृह्यते। कश्चन दूरे कश्चन पदार्थः भवति तच्च पदार्थः नाम इतः किञ्चित् दूरे पश्यामश्चेत् स्पष्टतया तस्य ज्ञानं न भवति परन्तु अयं पदार्थः पार्थिवः पदार्थः इति ज्ञायते। यथा दूरात् कश्चन पार्थिवः पदार्थः अगृहीत शुक्लादिरूप अविशेषेण इत्युक्ते रूपसामान्येन तस्य दर्शनं भवति। रूपसामान्येन गृह्यमाणे रूपवान् प्रख्यायते नाम पदार्थः अस्ति किञ्चित् रूपवद् द्रव्यमिति अवगम्यते। ततः किञ्चित् अग्रे गच्छामश्चेत् कश्चन आकारः आगच्छति। विशेषरूपं तु शुक्लादि तदापि न गृह्यते। तथा उपसर्जनपदार्थे संख्याविशेषरूपस्य एकत्वद्वित्वादिकस्य सम्बन्धे अविवक्षिते सति प्रकरणादिरूपनिमित्तवशात् कश्चन संख्यासामान्यस्य नाम एकत्वादिरूपसंख्याविशेषरूपः भागः तत्र प्रतीयते नाम संख्यासामान्यमेव प्रतीयते। तत्तद्विशेषाणां प्रतीतिः तत्र न भवति इत्यत्र द्वितीयपक्षस्य दृष्टान्ततया कारिकाप्रदर्शनम् एवं कृतमस्ति। तर्हि अस्य पक्षस्य उदाहरणानि द्वितीयपक्षस्य कानि उदाहरणानि इति चेत् अप्सु योनिः सूत्रम्। अप्सु योनिः उत्पत्तिः यस्य सः अप्सु योनिः। तत्र एकं सूत्रमस्ति अपो योनि यन्मतुषु इति वार्तिकमस्ति सूत्रं न। अपो योनि यन्मतुषु इति वार्तिकेन सप्तम्याः अलुप् अतः तत्र विभक्तेः श्रवणं भवति। अत्र संख्या अस्ति खलु का संख्या बहुवचनरूपा भवति। तत्र विद्यमान अप्सु इत्यत्र बहुवचनरूपा भवति। संख्या सामान्यं वक्तुं न शक्यते कुतः सप्तम्याः अलुप् अस्ति खलु संख्या अस्ति इत्यत्रैव तात्पर्यम्। सप्तम्यां जनेर्डः वर्षासु जातः हलदन्तात् सप्तम्याः सौम्यायाम् इत्यनेन सप्तम्याः अलुप् वर्षासु जातः। अत्रापि संख्या अस्ति बहुवचनरूपा अस्ति। अतः तर्हि पक्षद्वये किं किम् आगतमिति चेत् प्रथमपक्षे समस्तसंख्याविशेषे संसर्गिकरूपं समस्तसंख्याविशेषात्मकम् अभेदेकत्वमुक्तम्। द्वितीये तु समस्तसंख्याविशेष अनुगतरूपम् अन्यापोहरूपम् अभेदेकत्वरूपं हि सर्वसंख्यानाम् अभेदेकत्वरूपं हि सर्वसंख्यानां जातिरूपम् अनुगतं भवति। समस्तसंख्याविशेषरूपम् अभेदेकत्वमिति
लभ्यते। अवगतम्? एतावत्पर्यन्तं वाक्यपदीयोक्तपक्षत्रये पक्षद्वयं प्रदर्श्य तृतीयपक्षं परमसिद्धान्तत्वेन उपस्थापयति वस्तुतः जिज्ञासेव नानुभवसिद्धा इति। नाम पक्षत्रयं किं संख्याविशेषाणाम् अविभागेन सत्वं नाम संख्यासामान्येने भावं संख्यासामान्यं तत्र भासते द्वितीयः पक्षः। तृतीयः पक्षः संख्याभानमेव नास्ति। संख्याभानं कथं भवति इत्युक्ते अयं प्रश्नः तिष्ठति इत्युक्तं खलु, राज्ञः पुरुषो वा राज्ञोः पुरुषो वा राज्ञां पुरुषः वा इति वा यः अस्ति तत् पक्षः अस्ति वा नास्ति वा। विश्वरञ्जन आरम्भादारभ्य एतावत्पर्यन्तं किं जातम्? पक्षत्रयं भवति इति अनन्तरं प्रथमतः संशयः कः, किं जातम्, अनन्तरं पक्षत्रयं कथम् आगतम्? राज्ञः पुरुषः इति पदस्य इत्यस्य इति राज्ञः पुरुषः इति विग्रहस्य यदा प्रयोगः भवति प्रक्रियाकार्येण राजपुरुषः इति प्रयोगः यदा भवति तदा उत्तरपदात् तु विभक्तेः श्रवणमस्ति इति कृत्वा राजपुरुषः यदा भवति तदा तु विभक्तेः राजपुरुष इति समुदायात् विभक्तिः अस्ति इति कृत्वा तत्र उत्तरपदे विभक्तेः भानमस्ति, परन्तु उपसर्जनपदे तत्र तु विभक्तिः नास्ति, अतः विभक्तेः अभावात् तत्र संख्या अस्ति वा न वा इति शङ्का जायते। अस्यां शङ्कायाम् अवैधिकत्वसंख्या व्यवस्था कृता। तत्र वस्तुतः संख्यायाः प्रतीतिः तु अस्ति। तत् कथम् इति चेत् यतोहि न्यायः अस्ति कपिञ्जलान् आलभेत इति न्यायः अस्ति। कपिञ्जलाधिकरणेन तत्र यथा कपिञ्जलान् आलभेत इत्यत्र कपिञ्जलान् इति पदे कपिञ्जल सस् इति सस् प्रत्ययः अस्ति, तस्य अर्थः अस्ति बहुत्वम्। अतः तत्र बहुत्वपदस्य यदा प्रतीतिः भवति तदा त्रित्वस्य त्रीणां चतुर्णां बहुवचनं यदा बहुवचनं भवति तदा त्रीणां चतुर्णां पञ्चानां तत्र भानं भवति। उच्यते यतोहि तत्र त्रित्वस्यैव प्रथमतया बहुवचनेन ग्रहणं त्रित्वस्यैव प्रथमतः उपस्थितिः। अतः तत्र प्रथमातिक्रमणे कारणाभावात् तत्र त्रयाणाम् एव आलम्बनं भवति। तद्वत् राज्ञः पुरुषः राजपुरुष इत्यत्रापि संख्यात्वेन एकत्वस्यैव प्रथमोपस्थितित्वात् तत्र एकत्वस्यैव ग्रहणं भवति। प्रथमातिक्रमे कारणभावात् तत्र एकत्वस्यैव भानं भवति। अनन्तरं यथौषधरसाः सर्वे मधुन्याहितशक्तयः इति संख्याविशेषाणाम् अविभागेन अवस्थानं भवति इति प्रथमः पक्षः। प्रथमपक्षे वदति यत् संख्यात्वेन सर्वसंख्याभानं भवति इति प्रथमपक्षे। यथा यथौषधिरसाः इति कारिका तत्र प्रदर्शिता, एवमेव द्वितीयः पक्षः अस्ति यत् संख्यात्वेन सर्वसंख्यायाः भानं न भवति, अपि संख्यासामान्यस्य भानं भवति। तत्र किं प्रमाणम्, उदाहरणं किं चेत् भर्तृण कारिकाद्वयं तत्र प्रदत्तमस्ति, अग्रीयविशेषेण यथा रूपेण इति। एवञ्च भेदानां वा परित्यागात् संख्यात्मावात् स तथाविधः इति। एवञ्च तृतीयपक्षः तत्र तृतीयपक्षेपि वदति संख्याभानमेव न भवति। तृतीयपक्षः संख्याभानं उदाहरणं नास्ति। तृतीयपक्षे किम् उदाहरणं नास्ति। एतावता तृतीयपक्षः वयं नारब्धः। तृतीयपक्षे संख्याभानमेव न भवति इत्युक्ते राजपुरुषः इति
द्वितीयपक्षे तत्र संख्या बहुत्वबोधिका। कुतः अलुक् तत्र विभक्तिरस्ति। उपसर्जनपदार्थे सर्वत्र विभक्तेः लुक् भवति, अत्र तु उपसर्जनपदार्थे विभक्तेः अलुक्, अतः संख्या अस्ति बहुत्वबोधिका। तादृशानि सूत्राणि सन्ति, अतः तादृशेषु स्थलेषु किमपि कर्तुं न शक्यते। यदा पर्पादिभ्यष्टनु इत्यादि सूत्रेषु द्वित्वं नियमेन यथा भाति इत्यादिकं तु प्रथमपक्षस्य उदाहरणं। कुतः तत्र द्वित्वं नियमेन भासते। एवञ्च इदानीं तृतीयः पक्षः। एतावत्पर्यन्तं वाक्पदीयोक्तपक्षत्रये पक्षद्वयं प्रदर्श्य तृतीयपक्षं परमसिद्धान्तत्वेन उपपादयति। वस्तुतस्तु जिज्ञासैव नानुभवसिद्धा। ततः प्राक् पठन् नाम राज्ञः पुरुषः, राज्ञोः पुरुषः, राज्ञां पुरुषः इति सन्देहः भवति। अस्तु, अनन्तरं पठामः। तर्हि जिज्ञासैव नानुभवसिद्धा। जिज्ञासा नाम ज्ञातुमिच्छा। तत्र जिज्ञासायाः अनुभवः नास्ति। नाम राज्ञोः पुरुषः वा राज्ञां पुरुषः वा इति जिज्ञासा अनुभवसिद्धा नास्ति। तथा नास्ति कुत्रचित् लोके अनुभवः अस्ति। कुत्रचित् जनाः नाम कतिपय जनाः आगच्छन्ति भोजनार्थं। राजपुरुषः आगच्छति इत्युक्ते भोजनार्थम् एकः आगच्छति वा, द्वौ वा, त्रयः वा, पञ्च वा, दश वा। तत्र जिज्ञासा नास्ति चेत् राजपुरुषः इत्यनेन एकस्य पाकः भवति चेत् दश यान्ति चेत् जिज्ञासा भवति खलु। अतः तत्र जिज्ञासा अस्ति, लोके नास्ति कथं वक्तुं शक्यते। अतः तस्मिन् पक्षे कथं समाधानं वक्तव्यम्। तथात्वेव ज्ञानेच्छयोः समानप्रकारकत्वेन हेतुहेतुमद्भावात् तत्तद्रूपेण वाच्यता स्यादिति ध्येयमित्यादि ग्रन्थेन। तत्र पङ्क्तिः अस्ति। पङ्क्त्यर्थः कः चेत् वृत्तौ संख्यासामान्यरूप अभेदेकत्वसंख्याप्रतीतौ साधकत्वेन या विशेषजिज्ञासा उक्ता, नाम राज्ञः वा राज्ञोः वा राज्ञां वा इति या विशेषजिज्ञासा उक्ता, सा आदौ न अनुभवपदम् अधिरोहति। नाम अनुभवः तथा नास्ति। द्वयोः वा राज्ञोः वा राज्ञां वा इत्यत्र विशेषजिज्ञासा न अनुभवसिद्धा। येन तदनुरोधेन वृत्तौ निरुक्त अभेदेकत्वसंख्याभानं परिकल्प्येत। लिङ्गसंख्यान्वितं द्रव्यम् इत्युक्तेः द्रव्यस्य अव्यभिचारेण संख्यासहिचरितत्वात्। नाम प्रातिपदिकं सत्वं भवति चेत् लिङ्गसंख्यान्वितं द्रव्यमित्युक्ते द्रव्यस्य अव्यभिचारेण संख्यासहिचरितत्वात् यत्र यत्र द्रव्यत्वं तत्र तत्र संख्यात्वं, यत्र यत्र द्रव्यव्याप्तिः, यत्र यत्र द्रव्यत्वं तत्र तत्र संख्यात्वम् इति आनुमानिकसंख्यासामान्यज्ञानात् निरुक्तजिज्ञासायाः सम्भवात् तत्र विशेषजिज्ञासायाः स्वरसतः सिद्धत्वाभावेन स्ववासनाकल्पितत्वात् विशेषजिज्ञासायां वृत्तिजन्य सामान्य ज्ञान पूर्वकत्व नियमाभावाच्च वृत्तिजन्य सामान्य ज्ञान पूर्वकत्व नियमाभावाच्च न तादृश जिज्ञासा अभेदेकत्व संख्यायाः वृत्तिवाच्यत्वं कल्पयितुं प्रभवति। नाम एतावत्पर्यन्तं किमुक्तं विशेषजिज्ञासा न भवति इत्युक्तम्। विशेषजिज्ञासा यत्र भवति चिन्तितं खलु, राजपुरुषः आगच्छति इत्युक्ते एकः आगच्छति वा, द्वौ वा, दश वा इत्यत्र चेत् यदि तादृशजिज्ञासा भवति तस्मिन् स्थले किं कर्तव्यम् इति चेत् पूर्वं जानाति, ततः इच्छति, जानाति इच्छति यतते। किं जानाति इच्छति यतते। तत्र भूषणसारे किं प्रकरणं समासशुद्धिः सुबर्थे सुपाङ्कर्मादयोऽप्यर्थः इत्यस्ति खलु।
तत्र जानाति इच्छति यतते एते त्रयः अपि सविषयकधातवः इति व्यवहारः नाम सविषयकधातवः नाम व्यापारमात्रबोधकाः फलं कदापि न बोधयन्ति जानाति इच्छति यतते सविषयकधातवः इति व्यवहारः तत्र घटं जानाति इत्यत्र कथं कर्मत्वम् इत्यस्मिन् प्रसङ्गे अयमागतः तत्र पूर्वं जानाति ततः इच्छति इत्यनुभवात् इच्छां प्रति किं कारणं ज्ञानं कारणम् इच्छां प्रति ज्ञानं कारणं भवति अज्ञानं विना तदिच्छायाः सम्भवः नास्ति तत्रापि ज्ञायमानं ज्ञानं यद्धर्मप्रकारकं यद्विशेषकं च भवति तद्धर्मप्रकारिकां तद्विशेषकामेव इच्छां बोधयति जनयति एवं यद्धर्मप्रकारिका यद्विशेषिका इच्छा भवति तद्धर्मप्रकारकं तद्विशेषकमेव ज्ञानं तादृश इच्छाकारणं भवति उदाहरणं पश्यन्तु यथा सुखत्वप्रकारिकायाः सुखविशेषिकायाः इच्छायाः सुखत्वप्रकारिका सुखविशेषिका या इच्छा भवति तादृश इच्छायाः किं कारणं सुखत्वप्रकारकं सुखविशेषकं ज्ञानं मम कारणं भवति सुखविशेषकं ज्ञानं कारणम् इत्येवं ज्ञानेच्छयोः समानप्रकारकत्वेन ज्ञानस्य इच्छायाः समानप्रकारकत्वेन नाम तत्र उभयोः हेतुहेतुमद्भावः हेतुहेतुमद्भावस्य दृष्टान्तत्वेन प्रदर्शितः दृष्टान्तत्वेन प्रकृतस्थले एकत्वत्वादि विशेषधर्मप्रकारकजिज्ञायाः कारणीभूत ज्ञानेपि एकत्वत्वादि विशेषधर्मप्रकारकत्वस्य अवश्याङ्गीकर्तव्यतया वृत्तौ उपसर्जन पदार्थादेव एकत्वत्वादि विशेषधर्म अवगतौ सत्यां तादृश जिज्ञासा उदयात् अत्यन्तासंभवात् विशेषजिज्ञासा भूतस्य सामान्य ज्ञानस्य नष्टत्वात् नाम सामान्य ज्ञानस्य नष्टत्वात् नाम विशेष ज्ञानं प्रति सामान्य ज्ञानं कारणं किम् उदाहरणं दण्डीपुरुषः इति ज्ञानं प्रति दण्डज्ञानं कारणं किं कः न्यायः तदुक्तं खलु दण्डीपुरुषः इति ज्ञानं प्रति दण्डज्ञानं कारणं ज्ञानं प्रति सामान्यज्ञानं कारणं विशेषजिज्ञासाभूतस्य सामान्यज्ञानस्य नष्टत्वात् तदवलम्बिनी विशेषजिज्ञासापि विनष्टा विशेषजिज्ञासाभूतस्य सामान्यज्ञानस्य नष्टत्वात् तदवलम्बिनी या विशेषजिज्ञासापि विनष्टा अवगतम् वृद्धिमिच्छतो मूलमपि ते नष्टमिति न्यायानुकारी वृत्तौ उपसर्जनपदात् संख्यात्वेन संख्याप्रतीतिकल्पनम् अयुक्तम् कुतः ज्ञानेच्छयोः समानप्रकारकत्वेन कार्यकारणनियमानुभवात् वृत्तौ एकत्वत्वादि तत्तत् विशेषरूपेण एव संख्यायाः वाच्यत्वस्य वक्तव्यत्वात् वृत्तौ उपसर्जनपदार्थ संख्यात्वेन सामान्य संख्या प्रतीतिः सुतरां न भवति सुतरां कल्पयितुं दुश्शक्यते परमार्थः तस्मात् संख्या विशेष अनवगतिरेव अभेदेकत्व संख्या जिज्ञासायाः तत्र जिज्ञासा न अनुभवसिद्धा अतः जिज्ञासायाः जिज्ञासा एव अनुभवसिद्धा नास्ति अतः संख्या विशेष अनवगतिरेव संख्या विशेषाणां गतिः नाम ज्ञानम् अनवगतिः तत्र बोधनं न भवति इति तृतीयः पक्षः प्रथमपक्षः कः विशेषाणां भानं द्वितीयः पक्षः
भानं तृतीयः पक्षः संख्याप्रतीतिरेव नास्ति तस्मात् संख्याविशेष अनवगतिरेव अभेदेकत्वसंख्या अभेदेकत्वसंख्या इत्यस्य भेदसहचरित एकत्वादिसंख्याविशेषस्य अभानमित्यर्थः न तु अभेदेकत्वसंख्याशब्दवाच्यम् अन्यत् किञ्चित् संख्यासामान्यमस्ति एवञ्च वृत्तौ उपसर्जनपदात् संख्यासामान्यप्रतीतिरपि नास्ति इति सुस्पष्टं संख्याविशेष अनवगतिरेव अभेदेकत्वसंख्या इति परमसिद्धान्तः एवं कृतं खलु इत्यपि मूले एतावदेव अस्ति अर्धपुटात्मकः भागः अस्ति विचारणं तु एतावान् अस्ति अस्माकम् अहम् एकवारम् इदानीं पठामि मूलभागं यः भागः जातः तदनन्तरं भवन्तः पठन्तु वृत्तिप्रसङ्गात् तत्र अभेदेकत्वसंख्या प्रतीयते इति सिद्धान्तं दृष्टान्तेन उपपादयति अभेदेकत्वसंख्याया वृत्तौ भानमिति स्थितिः कपिञ्जलालम्भवाक्ये त्रित्वं न्यायात् यथोच्यते संख्याविशेषाणाम् अविभागेन सत्वम् अभेदेकत्वसंख्या उक्तञ्च वाक्यपदीये यथौषधरसाः सर्वे मधुन्याहितशक्तयः अविभागेन वर्तन्ते संख्यां तां तादृशीं विदुः परित्यक्तविशेषं वा संख्यासामान्यं तत् उक्तञ्च वाक्यपदीये भेदानां वा परित्यागात् संख्यात्मा स तथाविधः व्यापारात् जातिभागस्य भेदापोहेन वर्तते अगृहीतविशेषेण यथा रूपेण रूपवान् प्रख्यायते न शुक्लादिर्भेदो भेदापोहस्तु गम्यते इति अस्याः वृत्तौ नाम समासादौ स्थानं न्यायसिद्धमिति भावः इति मतस्थितिः वैयाकरणानाम् अस्याः नाम अभेदेकत्वसंख्यायाः वृत्तौ नाम समासादौ स्थानं न्यायसिद्धमिति मतस्थितिः वैयाकरणानाम् अयं भावः राजपुरुषः इत्यादौ राज्ञः राज्ञोः राज्ञां वा अयं पुरुषः इति जिज्ञासा ज्ञायते विशेषजिज्ञासा च सामान्यज्ञानपूर्विकेति सामान्यरूपेण तत्प्रतीतिः शब्दादावश्यकी अतः तस्यां शक्तिरिति तस्याः एकत्वेन प्रतीतो न्यायमाः कपिञ्जलेति बहुत्वगणनायां तृत्वस्यैव प्रथमोपस्थितत्वात् तत्तद्रूपेण भानवत् एकत्वस्य सर्वतः प्रथमोपस्थितत्वम् अस्ति इति भावः वस्तुतस्तु जिज्ञासेव नानुभवसिद्धा तथात्वेव ज्ञानेच्छयोः समानप्रकारकत्वेनैव हेतुहेतुमद्भावात् तत्तद्रूपेणैव वाच्यता स्यादिति ध्येयम् अवगतम् इदानीं किं कर्तव्यम् इदानीं प्रविशामि भवन्तः पुनः विचारं कुर्वन्तु अत्र सन्देहाः सन्ति चेत् सन्देहाः नास्ति तस्मात् संख्याविशेष अनवगतिरेव अभेदेकत्वसंख्या वस्तुतस्तु जिज्ञासेव नानुभवसिद्धा इत्यस्ति खलु अतः संख्याविशेष अनवगतिरेव अभेदेकत्वसंख्या फस्ट् पेज् इदानीं पक्षत्रयम् आरम्भे लिखितं खलु तत्तु दृढतया स्थापनीयम् अभेदेकत्वसंख्या वृत्तो भासते इति सिद्धान्तप्रतिपादनम् तत्र संख्याविशेषाणाम् अविभागेन अवस्थानम् परित्यक्तविशेषं संख्यासामान्यम् संख्याप्रतीतिरेवेति तृतीयः पक्षः नाम सिद्धान्तपक्षः कपिञ्जलान् आलभेत इत्यत्र सुतरां त्रित्वस्य प्रतीतिः भवति वा तत्र प्रयाणमेव खलु गणनायां
तृत्वस्यैव प्रथमतः उपस्थितिः। अतः त्रयाणामेव आलम्बनमिति साक्षात् मूलकारेणेव लिखितं खलु। कपिञ्जलान् आलभ्यते तत्र केवलं त्रित्वस्यैव भानं भवति। तथा अन्यानि यानि उदाहरणानि सन्ति यदा छात्रान् आनय तत्रापि त्रित्वस्य दृष्टान्ततया तत् प्रदर्शितं। छात्रानानया इति लौकिक उदाहरणानि। यदा मया छात्राः प्रथमवर्षीयाः द्वितीयवर्षीयाः भेदः, छात्राः आगच्छन्तु इति सामान्यरूपेण। यदि सिद्धांत संख्या प्रतीतिरेव नास्ति इति हाँ। संख्या प्रतीतिः नास्ति इति सिद्धान्तत्वेन स्वीक्रियते तर्हि प्रातिपदिकं सत्त्वरूपम् इत्यस्य विरोधः भवति। न न, संख्या प्रतीतिः नास्ति इत्यनेन प्रातिपदिकं सत्त्वं, परन्तु तस्मात् विभक्तिः उत्पन्ना। उत्पन्नायाः विभक्तेः लुक्कृतः। लुक्कृत समासे सति प्रातिपदिकसंज्ञा भवति। प्रातिपदिकसंज्ञां स्वीकृत्य खलु अस्माभिः सुबोधात् प्रातिपदिकः इत्यनेन लुक्कृतः। एवञ्च अत्र क्लियर् पिक्चर् आगतं खलु। इतोपि संख्याविवक्षानिर्णयः अस्ति। तदपि रात्रौ तदपि पठामः। तत् पठामश्चेत् तत् प्रकरणद्वयं गच्छति। श्वः नूतनं प्रकरणं पठामः, भावप्रत्ययः। इदानीं पठतु मूलम्। द्वितीयपक्षे यत् तत्र दर्शितं सप्तम्यान् जनरेटः तस्य किं फलं तर्हि? तस्य किं फलं? जिज्ञासा एव न जायते सिद्धान्तेन स्वीक्रियते। कुतः तत्र विभक्तेः श्रवणमस्ति। तत्र विभक्तेः श्रवणं नास्ति, तत्र कल अयं विचारः। तत्र विभक्तेः अलुकृतः, परन्तु बहुत्वबोधिका संख्या वर्षासु जातः। एवं वर्पादिभ्यष्टन् इत्यत्रापि तत्र नियततया द्वित्वं भासते। वर्पाभ्यां जरति। सन्देहः कोऽपि नास्ति। सन्देहः नास्ति इत्यत्र प्रमाणद्वयम्। सम्यक् अवगतं चेत् सन्देहः नास्ति, किमपि न अवगतं चेदपि सन्देहः न भवति। इदानीं भवतां कृते कतिपयप्रश्नाः भूषणसारे एव। चैत्रः पचति, ततः प्राक् भवति। कर्तृकर्मणोः आख्यातार्थत्वम् अस्ति खलु। आख्यातार्थत्वे किं प्रमाणम्? कर्तृकर्मणोः नाम तिङ्गर्थत्वे किं मानम्? धात्वर्थः अस्ति वा? न प्रमाणं मया पृष्टम्। एकं सूत्रं भवति किं? नन् अनयोः आख्यातार्थत्वे किं मानम् इति पङ्क्तिः। ननु अनयोः नाम कर्तृकर्मणोः आख्यातार्थत्वे किं मानम् इत्युक्ते लक्कर्मणि च भावे चाकर्मकेभ्यः इति सूत्रमेव मानम्। लक्कर्मणि च भावे चाकर्मकेभ्यः इति सूत्रम्। अवगतं वा? लक्कर्मणि च भावे चाकर्मकेभ्यः इति सूत्रमेव मानम्। तस्य कर्तृकर्मणोः आख्यातार्थत्वे नाम तिङ्गर्थत्वे। आख्यातं नाम किं? तिङन्तम्। आख्यातं नाम तिङन्तम्। कुतः? आख्यातम् आख्यातेन क्रिया सातत्ये। पिबत खादत, खादत मोदत। धातोः कुत्र शक्तिः? सम्यक् वक्तव्यम्। सन्देहास्पदं वदन्ति भवन्तः।
धातोः कुत्र शक्तिः? फलव्यापारे, नाम फले व्यापारे च, नाम धातुः फलव्यापार उभयवान्। कथम्? एकवृन्तगतफलद्वयन्यायेन। जानन्ति वा न वा? एकवृन्तगतफलद्वयन्यायः नाम जानन्ति? आम्रवृक्षः भवति खलु, आम्रवृक्षः तत्र एवं भवति, तस्य फलद्वयं भवति। एकवृत्तगतफलद्वयन्यायेन धातोः फले व्यापारे च शक्तिः। एतत् अवश्यं ज्ञेयः। अतः कर्तृकर्मणोः आख्यातार्थत्वे मानं किं भवति? लक्कर्मणि च भावे चाकर्मकेभ्यः। एवं फलव्यापार उभयवान् धातुः, धातुः फले व्यापारे च शक्तिः। चैत्रः पचति, कः प्रयोगः? कर्मणि प्रयोगः चैत्रेण। चैत्रः पचति इति वाक्यात् कर्मबोधः भवतु। चैत्रेण पच्यते इति वाक्यात् कर्तृबोधः भवतु। भवति वा न वा? तत्र न भवति इति एकं वाक्यमस्ति। कुतः? कर्तृकर्मणोः आख्यातत्वे मानं लक्कर्मणि च भावे चाकर्मकेभ्यः। आख्यातम् उभयत्र वर्तते खलु। कर्तृकर्मशक्तत्वे कर्तरि कर्मणि च शक्तः अस्ति। तर्हि कर्तृपदात् कर्मणः, कर्मपदात् कर्तुः बोधः कुतो न भवति इति चेत् फलव्यापारयोस्तत्र फले तन्व्यक्षणादयः व्यापारे शप्ष्णमाद्यस्तु द्योतयन्त्याश्रयान्वयम्। नाम कर्तृबोधः कुत्र भवति, कर्मबोधः कुत्र भवति इति चेत् यत्र यत्र शबादिसमभिव्याहारः तत्र तत्र कर्तृबोधकत्वम् आख्यातस्य। यत्र यत्र यगादिसमभिव्याहारः आख्यातस्य तत्र तत्र कर्मबोधकत्वम्। यत्र यत्र यगादि नाम शबादिसमभिव्याहारः, शबादिविकरणप्रत्ययाः सन्ति खलु। यत्र शबादिसमभिव्याहारः अस्ति तत्र तत्र कर्तृबोधकत्वम्। यत्र यत्र यगादिसमभिव्याहारः तत्र तत्र कर्मबोधकत्वम्। अन्वयव्याप्तिः व्यतिरेकव्याप्तिः। यत्र यत्र शबादिसमभिव्याहारः आख्यातस्य तत्र तत्र कर्तृबोधकत्वम्। यत्र यत्र यगादिसमभिव्याहारः तत्र तत्र आख्यातस्य कर्मबोधकत्वम्। कः श्लोकः? फलव्यापारयोस्तत्र फले तन्व्यक्षिणादयः व्यापारे श्रेप्ष्णमाद्यास्तु द्योतयन्त्याश्रयान्वयम्। तुल्ययोगक्षेमौ, तुल्ययोगक्षेमौ कः अर्थः? योगः क्षेमः, योगक्षेमं वहाम्यहम्। कस्य ध्येयवाक्यमिदम्? LIC ध्येयवाक्यं तत् खलु। योगक्षेमं वहाम्यहम्। अतः योगक्षेमं वहाम्यहं श्रीकृष्णस्य तत् इदं ध्येय। कुत्र श्लोकः इत्युक्ते भगवद्गीतायां श्लोकः। ध्येयवाक्यं कस्य इत्युक्ते LIC किं करोति? योगक्षेमः नाम भूषणसारे किमस्ति? योगः क्षेमः नाम योगः जातः।
अलब्धस्य लाभो योगः किम् अलब्धस्य लाभो योगः क्षेमः नाम लब्धस्य परिरक्षणं क्षेमः अलब्धस्य तुल्ययोगक्षेमो इत्यस्ति तत्रैव अलब्धस्य लाभो योगः लब्धस्य परिरक्षणं नाम 10 crores तस्य आगतं लाटरी मध्ये योगः आगतः यद् आगतं तस्य परिरक्षणं कर्तव्यं खलु नो चेत् अद्यागतं चेत् श्वप्रातरभ्यन्तरे सर्वं जीरो भवति अतः अलब्धस्य लाभो योगः लब्धस्य परिरक्षणं क्षेमः क्रिया कतिविधा भवति क्रिया कतिविधा वदतु भोः सत्यमेव उक्तं वदतु कतिधा द्विविधा कथं सिद्धक्रिया साध्यक्रिया सिद्धक्रिया साध्यक्रिया सिद्धाक्रिया साध्याक्रिया पश्यन्तु भवन्तः जानन्ति तत्तु किमर्थम् इत्युक्ते चिन्तनं न क्रियते तदेव दोषः अहं यद्यत् पृच्छामि तत् समाधानं भवन्तः जानन्ति परन्तु तत् चिन्तनं नास्ति इति कृत्वा अन्तर्गुडगुडायते बहिः नायाति खलु अतः किञ्चित् पुनः पुनः चिन्तनं कर्तव्यम् एवम् अवगतो वा न वा अनभ्यासे विषं विद्या अस्तु मास्तु इदानीम् अत्र कति कारिकाः सन्ति अभेदैकत्वसङ्ख्यानिरूपणे चतस्रः कारिकाः पठनीया कारिकाः एकस्मिन् दिने प्राचीनपाठ यः भागः अधीतः तस्य भागस्यापि सर्वस्यापि वाचनं कंठस्थं कृत्वा वाचनं कर्तव्यम् अन्तिमदिने बुधवासरे वा गुरुवासरपर्यन्तं भवामि गुरुवासरे अन्तिम सायङ्काले अधीतभागस्य वाचनं मूलमलम् इण्ट्रेस्ट् मास्तु केवलं मूलभागस्य अथवा मास्तु सर वयं परीक्षां लिखामः इति वदन्ति चेदपि परीक्षां कुर्मः परीक्षां लिखन्ति न शतं वद एकं मा लिख जानन्ति वा शतं वद एकं मा लिख परीक्षा मास्तु वदन्तु इतोपि अत्र सन्देहाः सन्ति वा न इतोपि अत्र भूषणसारे एवमस्ति कर्म कतिविधम् सुबर्थविचारः आसीत् वा सुबर्थविचारः कदा अधीतं भवद्भिः प्रथमवर्षे इदानीं गते सेमिस्टर् तद् गतं कर्म कतिविधं भवति कर्मसंज्ञाविधायकसूत्रं किम् कर्म तेन सूत्रेण कस्य कर्मसंज्ञा विधीयते सूत्रार्थः अस्ति कस्य विधीयते सूत्रे अस्ति ईप्सितमस्य कर्मसंज्ञा विधीयते अनन्तरम् एकं सूत्रमस्ति
तथायुक्तं च अनीप्सितं। तर्हि अनेन सूत्रेण कस्य कर्मसंज्ञा विधीयते? अनीप्सितस्य कर्मसंज्ञा विधीयते। ग्रामं गच्छन् तृणं स्पृशते, ग्रामं गच्छन् तृणं स्पृशते, मुख्यं कर्म गमनकर्म, तृणस्पर्शनमस्ति खलु, तत् अनीप्सितं कर्म, एव न वा? प्रधानं कर्म परीक्षालेखनम्, अप्रधानं कर्म अत्र गमनं खलु। ग्रामं गच्छन् तृणं स्पृशति, ओदनं भुञ्जानो विषं भुङ्क्ते। ईप्सितं कर्म अनीप्सितं कर्म। अत्र कर्मणः सप्तविधत्वम् उक्तम्। कर्म सप्तविधम्। निर्वर्त्यं च विकार्यं च प्राप्त्यं चेति त्रिधा मतम्। अनन्तरं निर्वर्त्यं च विकार्यं च प्राप्त्यं चेदं तच्चेप्सितमं कर्म। चतुर्था अन्यत्तु परिकल्पितम्। औदासीन्येन यत् प्राप्यं यच्च कर्तुरनीप्सितम् इति इत्यनेन कर्मणः सप्तविधित्वं निरूपितम्। साधुत्वं चाष्टकस्यास्य क्रियैवेत्यवधार्यताम्। संबोधनान्तं कृत्वोऽर्थाः कारकं प्रथमोऽवतिः इत्यस्ति खलु, तेन साधुत्वं चाष्टकस्यास्य क्रियैव इत्यवधार्यताम्। भवतु। इदानीं कियत्पर्यन्तं? पञ्चवादनपर्यन्तं वा? अनन्तरं कक्षा अस्ति वा भवतां? पुनः सायङ्काले भवताम् इतः परं कक्षा नास्ति। इदानीम् इतः परं विरामावसानम्। अल्प आहार। आहारः इत्युक्ते आहार अल्प एव, अधिकः मास्तु, अल्प एव आहारः। वैयाकरणाः खलु वयं वैयाकरणाः। वैयाकरणानां कुत्र शक्तिः? वाचिशक्तिः। कश्चन आगच्छति चेत् आगच्छन्तु, आगतो वा, आगच्छ, व्यङ्ग्यः। भवन्तः महान्तः, भवत्सदृशाः न सन्ति इति एकं वाक्यं। ताम भवन्तः महान्तः सन्ति, आगच्छन्तु। भेदः अस्ति वा न वा? नाम शब्दे शक्तिरस्ति, अस्माकं शब्दे शक्तिरस्ति। कालान्तरे पश्यामः। यथा मधुन्याहितशक्तयः अविभागेन वर्तन्ते इत्यस्ति खलु, न केवलम् अस्माकं व्याकरणं, सर्वत्र प्रवेशः अपेक्षितः। साहित्ये वा सर्वत्र साहित्यमधीतं वा, काव्य नाटकादिकम् अभिज्ञानशाकुन्तलम्, कालान्तरे द्रष्टव्यम्। सर्वेपि भावी अध्यापकाः खलु, अतः यदावश्यकं भवति तत्सर्वं कर्तव्यमेव। भवतां समेषां प्रान्तः अत्रैव वा? बिहार। भवताम् अत्रैव, सर्वे अत्रत्याः एव। यथाग्निर्दाहिका शक्ति रामकृष्णे स्थिता हि या सर्वविद्या स्वरूपान्तां शारदां प्रणमाम्यहम्।
शारदां प्रणमाम्यहम्।